चित्सभानायकं वन्दे चिन्ताधिकफलप्रदम् अपर्णास्वर्णकुम्भाभकुचाश्लिष्टकलेबरम् विराट्हृदयपद्मस्य त्रिकोणे शिवया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु श्रुतिस्तम्भान्तरे चक्रयुगे गिरिजया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु शिवकामी कुचाम्भोज सौर्यभागपरिष्कृतः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु करस्थडमरुद्धान परिष्कृतरवादमः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु नारद ब्रह्म गोविन्द वीणातालमृदङ्गकैः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु जैमिनीं व्याघ्रपाच्छेष स्तुतिस्मेरमुखम्बुजः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु किल्वविप्रैस्त्रयीमार्गपूजितां ह्रिसरोरुहः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु मन्त्रनूपुरपद्पद्मझणझणिददिङ्मुखः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु अष्टलक्ष्मीः प्रदातारम् शिष्टपालनतत्परम् इष्टार्थदायिनम् वन्दे ह्यष्टमूर्तिस्वरूपिणम् ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः यस्मात् सर्वं समुत्पन्नं चराचरमिदं जगति इदं नमो नटेशाय तस्मै कारुण्यमूर्तये ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितं शङ्करं करुणामूर्तिं प्रथितं शङ्करं करुणामूर्तिं प्रणम्य परजामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहराम्यया त्वत्तश्रुतं महादेवरजामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहराम्यया त्वत्तश्रुतं महादेव सर्वं नाम सहस्रकम् न तेषस्य तु नामानि न श्रुतानि मया प्रभो असकृत्प्रार्थितोऽपि तन्न तत्कथितवानसि इदानीं कृपया शम्भो वदवाञ्छाभिपूर्तये श्रीशिवः साधु साधु महादेवी पृष्ठं सर्वजगद्धितं पुराणारायण श्रीमान् लोकरक्षापरायणः क्षीराब्धोऽसुचिरं कालं साम्बमूर्तिधरं शिवं मामेकाग्रेण चित्तेन ध्यायन्यवसदच्युतः तपसा तस्य सन्तुष्टः प्रसन्नोऽहं कृपावशात् ध्यानात् समुत्थितो विष्णुर्लक्ष्म्या मां पर्यपूजयति तुष्टावविविधैः स्तोत्रैर्वेदवेदान्तसंहितैः वरं वरजहेवस्य यदिष्टं मनसि स्थितं तत्ते दास्यामि न चिरादित्युक्तः कमलेक्षणः प्राह मां परया भक्त्या वरं दास्यसि चेत् प्रभो रक्षार्थं सर्वजगतामसुराणां क्षजाय च सार्वात्मयोगसिद्ध्यर्थं मन्त्रमेकं ममादिश इति सम्प्रार्थितस्तेन माधवेनाहमम्बिके सञ्चिन्त्यानुत्तमं स्तोत्रं सर्वेषां सर्वसिद्धिदं नटेश नाम सहस्रमुक्तवानस्मि विष्णवे
तेन जित्वा सुरान् सर्वान् रक्ष सकलम् जगति सार्वात्म्ययोगसिद्धिम् च प्राप्तवानम्बुजेक्षणः तदेव प्रार्थयस्यद्य नाम साहस्रमम्बिके पठनान्मननाद्यस्य नृत्यम् दर्शयति प्रभुः सर्वपापहरम् पुण्यम् सर्वरक्षाकरम् नृणाम् सर्वैश्वर्यप्रदम् सर्वसिद्धिदम् मुक्तिदम् परम् वक्ष्यामि शृणु हे देवी नाम साहस्रमुत्तमम् ॐ अस्य श्रीनटेशसाहस्रनाम महामालामन्त्रस्य सदाशिवऋषिः महाविराट्छन्दः श्रीमन्नटेश्वरो देवता ॐ श्रीशिवाय नमः इति बीजम् ॐ अनन्तशक्तये नमः इति शक्तिः ॐ श्रीमहेश्वराय नमः इति कीलकम् श्रीनटेश्वरप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ नम्याय नमः अङ्गुष्ठाभ्याम् नमः ॐ स्वाहा नमः तर्जनीभ्याम् स्वाहा ॐ वषट्काराय नमः मध्यमाभ्याम् वषटे ॐ हुङ्काराय नमः अनामिकाभ्याम् हुम् ॐ वौषट्काराय नमः कनिष्ठिकाभ्याम् वौषटे ॐ फट्कराय नमः करतलकरपृष्ठाभ्याम् फटे ॐ नम्याय नमः हृदयाय नमः ॐ स्वाहा नमः शिरसे स्वाहा ॐ वषट्काराय नमः शिखायै वषटे ॐ हुङ्काराय नमः कवचाय हुम् ॐ वौषट्काराय नमः नेत्रत्रयाय वौषटे ॐ फट्कराय नमः अस्त्राय फटे ॐ भूर्भुवस्सुवरोम् इति दिग्बन्धः ध्यानम् ध्यायेत्कोटिरविप्रभम् प्रणयनम् शीतांशुगङ्गाधरम् दक्षाङ्घ्रिस्थितवामकुञ्चितपदम् शार्दूलचर्माम्बरम् वह्निण्डोलकराभजम् डमरुकम् वामे शिवाम् श्यामलाम् कल्हाराम् जपस्रक्षुकाम् कटिकराम् देवीम् सभेशम् भजे पूर्ण्याससुडोलवह्निजुगभृद्वामम् कराम्भोरुहम् धक्काच्छाक्षस्रकुत्वलाभयकरम् वामम् पदम् कुञ्चितम् उद्धृत्याधरभूतपृष्ठविलसत् दक्षाङ्घ्रिमर्धाम्बिकम् सामीवस्त्रसुवेणिदृक्कुचभरम् ध्यायेन्नटम् मेलनम् ध्यायेदात्मविमोहसंस्थितपदम् रक्तांशुकम् शङ्करम् किञ्चित् कुञ्चितवामपादमतुलम् व्यालम् बबाहुम् त्रिभिः वामे पौण्ड्रधनुश्च पाशदहनो दक्षे करैश्चाभयम् पौष्पम् मार्गणमङ्कुशम् डमरुकम् बिभ्राणमच्छच्छविम् लम् पृथिव्यात्मने गन्धम् कल्पयामि हम् आकाशात्मने पुष्पम् कल्पयामि यम् वायुवात्मने धूपम् कल्पयामि रम् वह्न्यात्मने दीपम् कल्पयामि वम् अमृतात्मने अमृतम् कल्पयामि संसर्वात्मने सर्वोपचाराणि कल्पयामि ॐ श्रीशिव श्रीशिवानाथ श्रीमान् श्रीपतिपूजितः शिवङ्करः शिवतरः शिष्टहृष्टः शिवागमः अखण्डानन्दचिद्रोपः परमानन्दताण्डवः अपस्मृजन्यस्तपादः कृत्तिवासाः कृपाकरः कालीवादः प्रियः कालः कालातीतः कलाधरः कालनेता कालहन्ता कालचक्रप्रवर्तकः कालज्ञः कामदः कान्तः कामारिः कामपालकः कल्याणमूर्तिः कल्याणी रमणः कमलेक्षणः कालकण्ठः कालकालः कालकूटविशासनः कृतज्ञः कृतिसारज्ञः कृशानः कृष्णपिङ्गलः करिचर्माम्बरधरः कपालीकलुषापहः कपालमालाभरणः कङ्कालः कलिनाशनः कैलासवासी कामेशः कविः कपटवर्जितः कमनीयः कलानाथशेखरः कम्बुकन्धरः कन्दर्पकोटिसदृशः कपर्दी कमलाननः कराब्जधृतकालाग्निः कदम्बकुसुमारुणः कमनीयनिजानन्दमुद्राञ्चितकराम्बुजः स्फुरड्डमर्णिभ्याननिर्जिताम्बोधिनिस्वनः उद्दण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः कव्यताण्डवसम्पन्नो महाताण्डववैभवः ब्रह्माण्डताण्डविस्फोटमहाप्रलयताण्डवः महोग्रताण्डवाभिज्ञः परिभ्रमणताण्डवः नन्दिनाट्यप्रियो नन्दीनटेशो नटवेषभृते
कालिकानाट्यरसिको निशानटननिश्चलः भृङ्गिनाट्यप्रमाणज्ञो भ्रमणायितनाट्यकृते वियदादिजगत्स्रष्टा विविधानन्ददायकः विकाररहितो विष्णुर्विराडीशो विरान्मयः विराड्हृदयपद्मस्थो विधिर्विश्वाधिको विभुः वीरभद्रो विशालाक्षो विष्णुबाणो विशाम्पतिः विद्यानिधिर्विरूपाक्षो विश्वयोनिर्वृषध्वजः विरूपो विश्वदिग्व्यापी वीतशोको विरोचनः व्योमकेशो व्योममूर्तिर्व्योमाकारो व्याजाकृतिः व्याघ्रपादप्रिजो व्याघ्रचर्मधृद्व्याधिनाशनः व्याकृतो व्यापृतो व्यापी व्याप्यसाक्षी विशारदः व्यामोहनाशनो व्यासो व्याख्यामुद्रारसत्करः वरदो वामनो वन्द्यो वरिष्ठो वज्रवर्मभृत् वेदवेद्यो वेदरूपो वेदवेदान्तवित्तमः वेदार्थविद्वेदजो निर्वेदाङ्गो वेदसंस्तुतः वैकुण्ठवल्लभो वश्यो वैश्वानरविलोचनः समस्तभुवनं व्यापी समृद्धिः सततोदितः सूक्ष्मात् सूक्ष्मतरः सूर्यः सूक्ष्मस्थूलत्ववर्जितः जह्नुकन्याधरो जन्मजरा मृत्युनिवारकः शूरसेनः शुभाकारः शुभ्रमूर्तिः शुचिस्मितः अनर्घरत्नखचितकिरीटो निकटे स्थितः सुधारूपस्तुराध्यक्षः शुभ्रो सुखधनः सुधीः भद्रो भद्रप्रदो भद्रवाहनो भद्रवत्सलः भदनेत्तहरो भद्रो भवद्नो भक्तिमन्निधिः अरुणः शरणः शर्वः शरण्यः शर्मदः शिवः पवित्रः परमोदारः परमापन्निवारकः सनातनस्तमः सत्यवादी समृद्धितः धन्वी धनाधिपो धन्यो धर्मगोक्ताधराधिपः तरुणस्तारकस्ताम्रस्तरिष्णस्तत्त्वबोधकः राजराजेश्वरो रम्यो रात्रिञ्चरविनाशनः गह्वरेष्ठो गणाधीशो गणेशो गतिवर्जितः पतञ्जलिप्राणनाथः परापरविवर्जितः परमात्मा परञ्ज्योतिः परमेष्ठी परात्परः नारसिंहो नगराध्यक्षो नादान्तो नादवर्जितः नमदानन्ददो नम्यो नगराजनिकेतनः दैव्योऽभिषक्प्रमाणज्ञो ब्रह्मण्यो ब्राह्मणात्मकः कृताकृतः कृशः कृष्णः शान्तिदशरभाकृतिः ब्रह्मविद्याप्रदो ब्रह्म बृहद्गर्भो बृहस्पतिः सद्यो जातस्तदाराध्यः सामगः सामसंस्तुतः अघोरोद्भुतचारित्र आनन्दवपुरद्गणीः सर्वविद्यानामीशान ईश्वरानामधीश्वरः सर्वार्थः सर्वधातुस्थः सर्वशास्त्रार्थसम्मतः सर्वज्ञः सर्वदस्थानः सर्वेशः समरप्रियः जनार्दनो जगत्स्वामी जन्मकर्मनिवारकः मोचको मोहविच्छेत्ता मोदनीयो महाप्रभुः युक्तकेशो विविशदो विश्वक्सेनो विशोधकः सहस्राक्षः सहस्राङ्घ्रिः सहस्रवदनाम्बुजः सहस्राक्षार्चितः सम्राट् सम्भ्राता सम्पदालयः बभ्रुर्बहुविधातारो बलप्रमथनो बली मनोभर्ता मनोगम्यो मननैकपरायणः उदासीन उपद्रष्टा मौनगम्यो मनीश्वरः अमाने मदनो मन्युरमानो मानदो मनुः यशस्वी यजमानात्मा यज्ञभुग्यजनप्रियः मेढुष्टमो मृगधरो मृकण्डुतनयप्रियः पुरुहूतः पुरद्देशी पुरत्रजविचारवान् पुण्यः पुमान् पुरुषयः पूषा पूर्णः पुरातनः शयानश्चन्तमश्चान्तश्चातकश्चामलाप्रियः भावज्ञो बन्धविच्छेत्ता भावातीतो भयङ्करः मनीषी मनुजाधीशो मिथ्याप्रत्ययनाशयः निरञ्जनो नित्यशुद्धो नित्यबुद्धो निराश्रयः निर्विकल्पो निरालम्बो निर्विकारो निरामयः निरङ्कुशो निराधारो निरपायो निरत्ययः गुहाशयो गुणातीतो गुरुमूर्तिर्गुहप्रियः प्रमाणः प्रणवः प्राणदः प्राणनायकः सूत्रात्मा सुलभस्वच्छः सूदरः सुन्दराननः कपालमालालङ्कारः कालान्तकवपुर्धरः दुराराध्यो दुराधर्षो दुष्टदूरो दुराधरः गुरुविज्ञेयो दुराचारनाशनो दुर्मदान्तकः सर्वेश्वरः सर्वसाक्षी सर्वात्मा साक्षिवर्जितः सर्वद्वन्द्वक्षयकरः सर्वापद्दिनिवारकः सर्वप्रियतमः सर्वदारिद्र्यक्लेशनाशनः द्रष्टादर्शयितादान्तो दक्षिणामूर्तिरूपभृति दक्षाध्वरहरो दक्षो दहरस्थो गजानिधिः
समदृष्टिस्तत्कामस्तनकादिमुनिस्तुतः पतिः पञ्चत्वनिर्मुक्तः पञ्चकृत्यपरायणः पञ्चयज्ञप्रियः पञ्चप्राणाधिपतिरव्ययः पञ्चभूतप्रभुः पञ्चपूजासन्तुष्टमानसः विघ्नेश्वरो विघ्नहन्ता शक्तिपाणीश्वरोद्भवः गूढो गुह्यतमो गोप्यो गोरक्षगणसेवितः सुव्रतः सत्यसङ्कल्पस्वसंवेद्यः सुखावहः योगगम्यो योगनिष्ठो योगानन्दो युधिष्ठिरः तत्त्वावबोधस्तत्तेजः तत्त्वभावस्तपोनिधिः अक्षरस्त्रक्षरस्त्रक्षः पक्षपातविवर्जितः माणिभद्रार्चितो मान्यो मायावी मान्त्रिको महान् कुठारभृत्कुलाद्वीषः कुञ्चितैकपदाम्बुजः यक्षराज्ञफलदो यज्ञमूर्तिर्यशस्करः सिद्धेशः सिद्धजनकः सिद्धान्तः सिद्धवैभवः रविमण्डलमध्यस्थो रजो गुणविवर्जितः वह्निमण्डलमध्यस्थो वर्षीयाम्बरुणेश्वरः सोममण्डलमध्यस्थः सोमः सौम्यः सुहृद्वरः दक्षिणाग्निर्गार्हपत्यो दमनो दानवन्तकः चतुर्वक्त्रश्चक्रधरः पञ्चवक्त्रः परन्तपः विश्वस्यायतनो वर्यो वन्दारुजनवत्सलः गायत्रीवल्लभो गार्ग्यो गायकानुगृहोन्मुखः अनन्तरूप एकात्मा स्वस्तरुर्व्याहृतिस्वधा स्वाहारूपो वसुमना वटुकः क्षेत्रपालकः श्राव्यश्चत्रुहरशूली श्रुतिस्मृतिविधायकः अप्रमेयो प्रतिरथः प्रद्युम्नः प्रमथेश्वरः अनुत्तमोऽनुदासीनो मुक्तिदो मुदिताननः ऊर्ध्वरेता ऊर्ध्वपादः प्रौढनः कामम्पटः महामायो महाग्रासो महावीर्यो महाभुजः महानन्दो महास्कन्धो महेन्द्रो महसान्निधिः भ्राजुष्मर्भावनागम्यो भ्रान्तिज्ञानविनाशनः महर्धिर्महिमाधारो महासेन गुरुर्महा सर्वभृत्सर्गः सर्वहृत्कोशसंस्थितः दीर्घपिङ्गजटाजोटो दीर्घबाहुर्दिगम्बरः सम्यद्वामः संयमेन्दः संशयच्छित्सहस्रदृक् हेतुदृष्टान्तनिर्मुक्तो हेतुर्हेरम्बजन्मभूः हेलाभिनिर्मितजगद्धेमश्वश्वो हिरण्मजः सकृद्विभातः संवेत्ता सदसत्कोटिवर्जितः स्वात्मस्थस्वायुधस्वामी स्वानन्यस्वांशिताखिलः रातिर्द्वादश्चतुष्पादस्वात्मबन्धहरस्वभूः वशीवरेण्यो विततो वज्रभृद्वरुणात्मकः चैदन्यञ्चिच्छिदद्वैतश्चिन्मात्रश्चित्सभाधिपः भूमा भूतपतिर्भाव्यो भूर्भुवो व्याहृतिप्रियः वाच्यवाचकनिर्मुक्तो वागीशो वागगोचरः वेदान्तकृत्कुरिजपादो वैद्युतः सुकृतोद्भवः अशुभक्षयगृज्योतिरनाकाशो विलेपकः आप्तकामो नुमन्तात्मा कामो भिन्नो ननुर्हरः अस्नेहः सङ्गनिर्मुक्तो ह्रस्वो दीर्घो विशेषकः स्वच्छन्दस्वच्छसंवित्तिरन्वेष्टव्यो श्रुतो मृतः अपरोक्षो वृणोलिङ्गो विद्वेष्टा प्रेमसागरः ज्ञानलिङ्गो गतिर्ज्ञानी ज्ञानगम्योपभासकः शुद्धस्फटिकसङ्काशः कृतिप्रस्तुतवैभवः हिरण्यबाहुः सेनानी हरिकेशो दिशाम्पतिः सस्पिञ्जरः पशुपतिस्त्रिषीमानद्धनाम्पतिः बभ्रुशो भगवान् भव्यो विव्याधिविगतज्जरः अन्नानाम् पतिरत्युग्रो हरित्येशोद्वजाकृतिः पुष्टानाम् पतिरव्यग्रो भवहेतर्जगत्पतिः आततावी महारुद्रः क्षेत्राणाम् पतिरक्षयः सूतस्तदस्पतिः सूरिरहन्त्यो वनपोवरः रोहितस्थपतिरवृक्षपतिर्मन्त्री सुवाणिजः कक्षाधिपो भुवन्तीशो भवाख्यो वारिवस्कृतः ओषधीशस्ततामीश उच्चैर्घोषो विभीषणः पत्तीनामधिपत्कृष्णगीतो धावन् ससत्पपः सहमानश्चक्रधर्माणि व्याधीनयमो यमः आम्याधिपतिरादित्यः ककुभक्तालको विदः निषङ्गेषु धिमानिन्द्रः तस्कराणामधीश्वरः निचेरुतः परिचरोरण्यानाम् पतिरद्भुतः श्रुतावीमुष्णताम् नाथः पञ्चाशद्वर्णरूपभृते नक्तञ्चरस्तकृन्तानाम् पतिर्गिरिचरो गुरुः कुलञ्चानाम् पतिः कूप्यो धन्वावीधनधारिवः आतन्वानश्चतानन्दो वृत्सो वृत्सपतिस्सुरः प्रातो व्रातपतिरविप्रो वरेजान् क्षुल्लकः क्षमी बिल्मीवरोची दुन्दुभ्य आहनन्दः प्रमर्शकः
धृष्णुर्दूतस्तीक्ष्णदंष्ट्रस्तुतं वा कुलवस्विखी श्रुत्यः पथ्यस्वतन्त्रस्तः काट्यो नीत्यः करोटिभृति सूद्यः सरस्यो वैशन्तो नाद्यो वट्यः प्रवर्षजः विद्युत्यो विशदो मेघ्यो रेष्म्यो वास्तुपो वसुः अग्रे वधोक्ते सम्पूज्यो हन्तादारो मयो भवः मयस्करो मातीर्थ्यः कूर्यः पार्यः पदात्मकः शङ्गः प्रदर्णो वार्यः फेन्यश्यष्टः प्रवाहजः मुनिरातार्य आलाड्यस्तिगत्यः किं शिलाभिदः कुलस्तिः क्षयणो वृष्ट्यो गोष्ठ्यो गोपरिपालकः शुष्क्यो हरित्यो लोप्याख्यः सूर्यः पर्ण्योणिमादिभूः वर्णशब्दः प्रत्यगात्मा प्रसन्नः परमोन्नतः शीघ्र्यशीभ्य आनन्दः क्षयद्वीरः क्षराक्षरः पाशिपातकसंहर्ता तीक्ष्णेषु तिमिरापहः पराभयप्रदो ब्रह्मपुच्छो ब्रह्मविदाम्बरः ब्रह्मविद्या गुरुर्गुह्यो गुह्यते समभीष्कृतः कृतान्तकर्तृजाधारकृतीकृपणरक्षकः नैष्कर्म्यदो नवरदस्त्रिस्थः त्रिपुरभैरवः त्रिमातृकस्त्रिवृद्रोपतृतीयस्त्रिपुणादिकः त्रिधामातृजगद्धेतुस्त्रिकर्ता त्रिजगूर्ध्वकः प्रपञ्चोपशमो नाम रूपद्वयवर्जितः प्रकृते सप्रतिष्ठाता प्रभवः समतः पथि सुनिश्चितार्थोराब्धान्तस्तत्त्वमर्थस्तपोनिधिः स्थितः प्रमाता प्राग्वर्ती सर्वोपनिषदाश्रयः विशृङ्खलो वियद्धेदुर्विषणो विद्रमप्रभः अखण्डबोधो खण्डात्मा खण्डामण्डलमण्डितः अनन्तशक्तिराचार्यः पुष्करः सर्वपूर्णः पुरजित्पूर्वजः पुष्पः सः पुण्यफलप्रदः ध्यानगम्योऽध्यादृरूपो ध्येयो धर्मविदाम्बरः अवशस्वशस्थानन्तर्यामी शतक्रतुः कूटस्थः कूर्मपीठस्थः कूष्माण्डग्रहमोचकः कूलङ्कषकृपासन्धः कुशले कुङ्कुमेश्वरः गदाधरो गणस्वामी गिरिष्ठस्तोमरायुधः यवनो जगदाधारो जमदग्निर्जराहरः जटाधरो मृताधारो मृतांशुरमृतोद्भवः विद्वत्तमो विदूरस्थो विश्रमो वेदनामयः चतुर्भुजः शततनुश्रमिताखिलकौतुकः औषट्कारो वषट्कारो हुङ्कारः फट्करः पटुः ब्रह्मिष्ठो ब्रह्मसूत्रार्थो ब्रह्मज्ञो ब्रह्मचेतनः गायको गरुडारूढो गजासुरविमर्दनः गर्वितो गगनावासो ग्रन्थित्यजविभेदनः भूतमुक्ताविळेतन्तुर्भूतपूर्वो भुजङ्गभृते अतर्क्यस्तु करस्तारस्तत्कामात्रः सदाशिवः शक्तिपादकरश्शक्तः शाश्वतश्रेयसान्निधिः अजीर्णः सुकुमारोऽन्यः पारदर्शी पुरन्दरः अनावरणविज्ञानो निर्विभागो विभावसुः विज्ञानमाप्रो विरजा विरामो विविधाश्रयः विदग्धमुग्धवेषाढ्यो विश्वातीतो विशोकदः मायानाट्यविनोदज्ञो मायानटनशिक्षकः मायानाटककृन्मायी मायायन्त्रविमोचकः वृद्धिक्षयवनिर्मुक्तो विद्योतो विश्ववञ्चकः कालात्मा कालिकानाथः कार्कोटकविभूषणः षडोर्मरहितस्तव्यः षड्गुणैश्वर्यदायकः षडाधारगतस्साङ्ख्यः षडक्षरसमाश्रयः अनिर्देश्यो निलोगम्यो विक्रियो मोहवैभवः हेयादेयविनिर्मुक्तो हेलागलितताण्डवः अपर्यन्तो परिच्छेद्यो गोचरो रुग्मोचकः निरंशो निगमानन्दो निरानन्दो निदानभूः आदिभूतो महाभूतस्वेच्छाकलितविग्रहः निस्पन्दः प्रत्यजानन्दो निर्निमेषो निरन्तरः प्रबुद्धो परमोदारः परमानन्दसागरः संवित्सारः कलापूर्णः सुरासुरनमस्कृतः निर्वाणदो निर्वतिस्थो निर्वीरो निरुपाधिकः आभास्वरः परन्तत्त्वमादिमः पेशलः कविः संसान्त सर्वसङ्कल्पः संसदीशः सदोदितः भावाभावविनिर्मुक्तो भारूपो भावितो भरः सर्वातीतः सारकरः साम्बः सारस्वतप्रदः सर्वकृत् सर्वमजः सत्तावलम्बकः केवलः केशवः केलीकरः केवलनायकः इच्छानिच्छाविरहितो विकारी वीर्यवर्धनः विजिघत्सो विगतभिर्विपिपासो विभावनः विश्रान्तिभूर्विवसनो विघ्नहर्ता विबोधकः वीरप्रियो गीतभजो विन्ध्यदर्पविनाशनः वेतालनटनप्रीतो वेतन्दत्वकृताम्बरः वेलातिलङ्घितरुणो विलासी विक्रमोन्नतः वैराग्यशेवधरविश्वभोक्ता सर्वोर्ध्वसंस्थितः महाकर्ता महाभोक्ता महासंयन्मयो मधु मनोवचोभिरग्राह्यो महाबिलकृतालयः अनहङ्कृतिरच्छेद्य स्वानन्दैकघनाकृतिः संवर्ताग्निधरः सर्वान्तरस्थः सर्वदुर्ग्रहः
सम्पन्नः सङ्क्रमस्तन्त्री सन्दोग्ध्यासकलोर्जितः सम्प्रवृद्धः सन्निकृष्टः संनिमृष्टः समग्रदृगे संयमस्थः संहृदिस्थः सम्प्रविष्टः समुत्सुकः सम्प्रहृष्टः सन्निविष्टः संस्पष्टः सम्प्रमर्दनः सूत्रभूतस्वप्रकाशः समशीलः सदाविदः सत्त्वसंस्थः सुषुप्तिस्थः सुकल्पः सत्स्वरूपकः सङ्कल्पोल्लासनिर्मुक्तः समनीरागचेतनः आदित्यवर्णः सञ्ज्योतिः सन्नग्दर्शनतत्परः महातात्पर्यनिलयः प्रत्यग्ब्रह्मैक्यनिश्चयः प्रपञ्चोल्लासनिर्मुक्तः प्रत्यक्षः प्रतिभात्मकः प्रवेगः प्रमदार्धाङ्गः प्रार्थनपरायणः योगयोनिर्यथाभूतो यक्षगन्धर्ववन्दितः जटिलश्चटुलापाङ्गो महानटनलम्पटः पाटलांशपटुतरः पारिजातद्रुमूलकः पापाटवे बृहद्भानुर्भानुमत्कोटिकोटिभः कोटिकन्दर्पसौभाग्यसुन्दरो मधुरस्मितः लास्यामृताब्धिलहरी पूर्णेन्दुः पुण्यगोचरः रुद्राक्षस्रङ्मयाकल्पः कल्हारकिरणद्युतिः अमूल्यमणिसम्भास्तत्फणीन्दरकरकङ्कणः इच्छत्विलोचनानन्दकन्दलः कुन्दपाण्डरः अगम्यमहिमाम्बोधिरणोपम्येशो निधिः चिदानन्दनटाधीयच्चित्केवलवपुर्धरः चितेजरसम्पूर्णः श्रीशिवश्रीमहेश्वरः ॐ नम्याय नमः हृदयाय नमः ॐ स्वाहा नमः शिरसे स्वाहा ॐ वषट्काराय नमः शिखायै वषटे ॐ हुङ्काराय नमः वचाय हुम् ॐ वौषट्काराय नमः नेत्रत्रयाय वौषटे ॐ फट्कराय नमः अस्त्राय फटे ॐ भूर्भुवस्सुवरो इति दिग्विमोकः ध्यानम् ध्यायेत्कोटिरविप्रभम् प्रणयनम् शीताम् सुगङ्गाधरम् दक्षाङ्घ्रिस्थितवामकुञ्चितपदम् शार्दूलचर्माम्बरम् वह्निन्दोलकराभयम् डमरुकम् वामे शिवाम् श्यामलाम् कल्हाराम् जपस्रक्षुताम् कटिकराम् देवीम् सभेशम् भजे ऊर्ण्याससुडोलवह्निसुतभृद्वामम् कराम्भोरुहम् दत्ताच्छाक्षस्रकुत्कलाभयकरम् वामम् पदम् कुञ्चितम् उद्धृत्याधरभूतपृष्ठविलसद्दक्षाङ्घ्रिमर्धाम्बिकम् सामीवस्त्रसुवेण कृत्कुचभरम् ध्यायेन्नटम् मेलनम् ध्यायेदात्मविमोहकम् स्थितपदम् दत्ताम् शुकम् शङ्करम् किञ्चित् कुञ्चितवामपादमतुलम् यालम् बबाहुम् त्रिभिः वामे पौण्ड्रधनुश्च पाशदहनो दक्षे करैश्चाभजम् पौष्पम् मार्गणमङ्कुशम् डमरुकम् बिभ्राणमच्छच्छविम् लम् पृथिव्यात्मने गन्धम् कल्पयामि अम्माकाशात्मने पुष्पम् कल्पयामि यम् वायुवात्मने धूपम् कल्पयामि तम् मह्नात्मने दीपम् कल्पयामि त्वम् अमृतात्मने अमृतम् कल्पयामि तम् सर्वात्मने सर्वोपचाराणि कल्पयामि ॐ इति ते कथितम् देवी नटराजस्य सुन्दरम् नाम्नाम् सहस्रमत्यन्तम् गोप्यन्नेदम् प्रकाशयेत् सर्वसिद्धिकरम् पुण्यम् सर्वविद्याविवर्धनम् सम्पत्तदमिदम् नृणाम् सर्वापघ्नमघापहम् आभिचारप्रयोगादिमहाकृत्यनिवारणम् अपस्मारमहाव्याधिज्वरकुष्ठादिनाशनम् अत्युत्पातभयक्षोभाभिचारप्रयोगादिमहाकृत्यनिवारणम् अपस्मारमहाव्याधिज्वरकुष्ठादिनाशनम् अत्युत्पातभयक्षोभ क्षुद्रशान्तिदकारणम् कूष्माण्डरुद्रवेताल शाकिन्यादिभयापहम् स्मरणादेव जन्तूनाम् ब्रह्महत्यादिनाशनम् तस्मात् परतरम् स्तोत्रम् नास्ति लोकत्रयम्बिके एतन्नाम सहस्रस्य पठनात् सकृते बहि महापातकयुक्तोऽपि शिवसायुज्यमाप्नुयात् प्रयोगलक्षणम् मुखे शृणुशीलस्तेऽधुना पञ्चम्यामथमाष्टम्याम् दशम्याम् वा विशेषतः स्नात्वा शुभासने स्थित्वा ध्यायम् श्रीनटनायकम् प्रजपेत् द्वादशावृत्त्या सर्वान् कामान् लभेन्नरः आर्द्रायाम् प्रातरारभ्य नटराजस्य सन्निधौ आसायम् प्रजपेदादिति एवम् संवत्सरत्रयम् तस्य भक्तस्य देवेशो नटनम् दर्शयेत् प्रभुः बिल्ववृक्षस्य निकटे त्रिवारम् प्रजपेदितम् षड्भिर्मासैर्महेश्वर्यम् लभते न चिरम् नरः अनेन स्तोत्रराजेन मन्त्रितम् भस्मधारयेति भस्मावलोकनान् मृत्युर्वश्यो भवति तत्क्षणात् सलिलम् काशयेत् धीमान् मन्त्रेणानेन मन्त्रितम् सर्वविद्यामयो भूत्वा व्याकरोत्यश्रुतादिकम्
नाटकादिमहाग्रन्थम् कुरुते नात्र संशयः चतुर्थ्यन्तम् समुच्चार्य नामैकैकम् सतो जपेति पञ्चाक्षरम् तथा नाम्नाम् सहस्रम् प्रजपेत् क्रमात् एवम् त्रिवारम् मासानामष्टाविंशतिके गते निग्रहानुग्रहौ कर्तुम् शक्तिरस्योपजायते नाम्नामादौ तथान्ते च पञ्चाक्षरमहामनुम् जप्त्वा मध्यस्थितम् नाम निर्नमोऽन्तम् सदा सकृति चतुर्थ्यन्तम् जपेत् विद्वान् त्रिवर्षम् च त्रिमासकैः अनिमादिमहासिद्धिरचिरात् प्राप्नुयात् ध्रुवम् सर्वेष्वपि च लोकेषु सिद्धस्तन्वितरेन्नरः लक्ष्मीबीजद्वयक्षिप्तमाद्यम् तम् नाम यः शिवे वाञ्छिताम् श्रियमाप्नोति सत्यमुक्तम् वरान्ने हल्लेखामन्त्रसंयुक्तम् पूर्ववत् संयुतम् जपेति योगसिद्धिर्भवेत् तस्य त्रिचतुःपञ्चवत्सरैः किमत्र बहुनोक्तेन या सिद्धिरभीप्सिता ताम् सिद्धिम् लभेन्मर्त्यः सत्यमेव मयोदितम् कण्ठदघ्नजले स्थित्वा त्रिवारम् प्रजपेदितम् विपूनुच्चाटयेत् शीघ्रम् एकैनेव सिनेन सह दक्षिणाभिमुखो भूत्वा धृत्वार्द्रवसनम् शुचिः शत्रुनामसमुच्चार्य मारयेति पदाङ्कितम् पठेदिदम् स्तवम् क्रोधात् सप्तग्रस्तस्त्रिभिर्दिनैः सरिपुर्मृत्युगेहस्य ध्रुवमातिथ्यभाग् भवेति हरिद्रजानकाधीशम् कृत्वा प्राणान् प्रतिष्ठिपेति पीतपुष्पैस्तमभ्यर्च्य स्तोत्रमेतज्जपेन्नरः स्तम्भयेत् सकलान् लोकान् किमिह क्षुद्रमानुषान् आदर्शनाय सर्वेषामुत्तराभिमुखो जपेति वाञ्छितायोषितः सर्वाः तथा लोकान्तरस्थिताः यक्षाश्च किन्नराश्चापि राजानो वशमाप्नुयुः कुम्भस्थितम् जलम् स्पृष्ट्वा त्रिवारम् प्रजपेदितम् महाग्रहगणग्रस्तान् अभिषेकम् चकारयेत् जलस्पर्शनमात्रेण मुच्यते च ग्रहादिभिः किमत्र बहुनोक्तेन सिद्ध्यन्त्यखिलसिद्धयः साक्षान्नटेश्वरो देवो वश्यो भवति शैलजे अस्मात् परतरा सिद्धिः का वास्ति कथय प्रिये निष्कामस्याचिरादेव ब्रह्मज्ञानमवाप्यते तस्मात् सर्वप्रयत्नेन यतिभिर्ब्रह्मचारिभिः वनस्थैश्च गृहस्थैश्च सर्वैर्जप्यम् प्रयत्नतः नित्यकर्मवदेवेदम् स्तोत्रम् जप्यम् सदादराति ब्रह्मादयोऽपि यन्नाम पाठस्यैव प्रसादकः सृष्टिस्थित्यन्तकर्तारो जगताम् चिरजीविनः यदिदम् मुनयः सर्वे हयग्रीवादयः पुरा पठित्वा परमाम् सिद्धिम् पुनरावृत्तिवर्जिताम् प्रापिरेतदिदम् स्तोत्रम् पठत्वमपि शैलजे अस्मात् परतरम् वेद्यम् नास्ति सत्यम् मयोदितम् ॐ नित्याकाशभैरवकल्पे प्रत्यक्षसिद्धिप्रदे उमामहेश्वरसंवादे पञ्चविंशतिमूर्तिप्रकरणे तत्त्वातीतनटेशसहस्रनाममाला महामन्त्रोपदेशो नाम एकोनषष्टितमोऽध्यायः एकोनषष्टितमोऽध्यायः ॐ यदक्षरपदभ्रष्टम् मात्राहीनम् तु यद्भवेत् तत्सर्वम् क्षम्यताम् देव नटेश्वर नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनातिरिक्तानि एतानि क्षमस्व परमेश्वर।